श्रीकृष्णकृतदुर्गास्तोत्रम् श्रीकृष्ण उवाच त्वमेव सर्वजननि मूलप्रकृतिरीश्वरी त्वमेवाद्यासृष्टिविधौ स्वेच्छया त्रिगुणात्मिका कार्यार्थे सगुणात्वं च वस्तुतो निर्गुणा परब्रह्मस्वरूपात्वं त्वं सत्यानित्या सनातनी तेजः स्वरूपा परमा भक्तानुग्रहविग्रहा सर्वस्वरूपा सर्वेशा सर्वाधारा परात्परा सर्वबीजस्वरूपा च सर्वपूज्या निराश्रया सर्वज्ञा सर्वतोभद्रा सर्वमङ्गलमङ्गल सर्वबुद्धिस्वरूपा च सर्वशक्तिस्वरूपिणि सर्वज्ञानप्रदा देवी सर्वज्ञा सर्वभाविनी त्वं स्वाहा देवदाने च पितृदानेष्वधा स्वयं दक्षिणा सर्वदाने च सर्व निद्रा त्वं च त्वं च तृष्णा त्वं चात्मनः प्रिया क्षुक्शान्तिक्षान्तिरीसा च कान्तिस्तुष्टिश्च शाश्वती श्रद्धा पुष्टिश्च तन्द्रा च लज्जा लज्जाशोभादया तथा सतां सम्पत्स्वरूपा श्रीर्विपत्तिरसतामिह प्रीतिरूपा पुण्यवतां पापीनां कलहाङ्कुरा शश्वत्कर्म मयि शक्तिः सर्वदा सर्वजीविनां देवेभ्यः स्वपदोदात्री धातुर्धात्री कृपामयि हिताय सर्वदेवानां सर्वासुरविनाशिनी योगनिद्रा योगरूपा योगदात्री च योगिनां सिद्धिस्वरूपा सिद्धिस्वरूपासिद्धानां सिद्धिदासिद्धयोगिनी माहेश्वरी च ब्रह्माणि विष्णुमाया च वैष्णवी भद्रदा भद्रकाली च सर्वलोकाभयङ्करी ग्रामे ग्रामे ग्रामदेवी गृहदेवी ग्रुह गृहे गृहे सतां कीर्तिः प्रतिष्ठा च निन्दात्वमशतां सदा महायुद्धे महामारि दुष्टसंहाररूपिणी रक्षास्वरूपाशिष्टानां मातेवहितकारिणि वन्द्या भुज्या स्तुतात्वं च ब्रह्मादीनां च सर्वदा ब्रह्मण्यरूपा विप्राणां तपस्या च तपस्विनां विद्याविद्यावतां प्रतिभा त्वं च बुद्धिर्बुद्धिमतां सतां मेधास्मृतिस्वरूपा च प्रतिभाप्रतिभावतां राज्ञां प्रतापरूपा च विषां वाणिज्यरूपिणी सृष्टो सृष्टिस्वरूपा त्वम् रक्षारूपा च पालने तथान्ते त्वं महामारी विश्वे विश्वेश्च पूजिते कालरात्रिर्महारात्रिर्मोहरात्रिश्च मोहिनी दुरत्यया मे मायात्वं यया सम्मोहितं जगत, यया मुग्धो हि विद्वांश्च मोक्षमार्गं न पश्यति इत्यात्मना कृतं स्तोत्रं दुर्गाया दुर्गनाशनम् पूजा काले पठेद्यो हि सिद्धिर भवति वाञ्चिताम् इति श्री ब्रह्म वेवर्थे महापुराणे द्वितीये प्रकृति खंडे नारद नारायण संवादे दुर्गाोपख्याने षष्ठितमोद्याये श्री दुर्गा स्तोत्रम्